ण्डात्काण्डात्क्ररोहन्ते परुषः परुषः परि देवानो लो प्रतनुसहस्रेण शतेन च या शतेन प्रतनोषि सहस्रेण विरोहसे तस्या देवीष्टके मदे वयम् अश्वक्रान्ते रथक्रान्ते विष्णुक्रान्ते वसुन्धर श्रीसाठाय तामि रच्छस्माम् पदे पदे गोविंदेरुं चरणिं लोकाधारिणी वध्रुतादि वराहेण कृष्णेन सधवाहुना तो मुक्ति पापं यमया दुष्टकुदन्तं मुच्यते दुद्ण। ब्रह्मदत्तासि कास्य बेना मृत्तिके देहि मे बुद्धिं त्वयि सर्वं प्रतिष्ठितं मृत्तिके प्रतिष्ठिते सर्वं